శ్రీమాద్రే నమ మోకపంచశతి నాలుగవ శతకం కటాక్షశతకంలోని ఎనభై ఒకటవ శ్లోకం నుండి తొంభైవ శ్లోకం వరకు కామాక్షిపి సుజనాస్తసంగే కంఠేన కందలిత కందలతకాలిమసంప్రదాయా ఉత్తం సకల్పిత కుటుంబ పోష नक्तं दिवप्रसवभूनयना भवन्ति नीलोत्पलप्रसवक्रान्तिनिदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षि कर्म जलधे कलशीसुतेन पाशत्रयाद्वयमी परिमोचनीयाः अत्यन्तचञ्चलम् अकृत्रिममञ्जनम् किम् झङ्कारभङ्गिरहिता किमु भृङ्गमाला धूमाङ्कुरः किमु हुताशनसङ्गहीनः कामाक्षि नेत्ररुचिनीलिमकन्दलीते कामाक्षि नित्यमयमञ्जलिरस्तु मुक्ती बीजाय विभ्रमपदोदयघूर्णिताय कन्दर्पदर्प पुनरुद्भवसिद्धिदाय कल्याणदाय तव देवि दृगञ्चलाय दर्पाङ्कुरो मकरकेतनविभ्रमाणाम् निन्दाङ्कुरो विदलितोत्पलचातुरीणाम् दीपाङ्कुरो भवतमिस्रकदम्बकानां कामाक्षि पालयतु मां त्वदपाङ्गपातः कैवल्यदिव्यमणिरोहणपर्वतेभ्यः कारुण्यनिर्झरपयः कृतमञ्जनेभ्यः कामाक्षि किङ्करितशङ्करमानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षणविभ्रमेभ्यः अल्पीय एव नवमुत्पलमं बहीना मीनस्य वा सरणिरम्बुरुहाञ्च किं वा दूरे मृगी दृगसमञ्जसमञ्जनं समंझ च तव तर्कयामः मिश्रीभवद्गरलपङ्किलशङ्करोरः सीमाङ्गणे किमपि रिङ्खणमादधानः हेलावधूतललितश्रवणोत्पलोऽसौ कामाक्षि बाल इव राजति ते कटाक्षः प्रौढीकरोति विदुषां नवसूक्तिधाटी शूताटवीशुबुधकोकिललाल्यमानम् माध्वीरसम्परिमलञ्च निरर्गणन्ते कामाक्षिवीक्षणविलासवसन्तलक्ष्मीः कूलङ्कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिनः सुलभं प्रवाहम् तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गीं कामाक्षि किं तव कटाक्षमहाम्बुवाहः